सर्वेभ्यः अस्माकं न्यायवर्गे भवतां सर्वेषां स्वागतम्। उद्देश प्रकरणम् अस्माभिः समाप्तं। तर्हि इदानीं लक्षणप्रकरणम् आरभ्यते। तर्हि तत्र प्रथममस्ति पृथ्वी इति। तर्हि ओके, मूले किम् उक्तमिति एकवारं पश्यामः। मूले अत्र न दत्तं, परन्तु तर्कसङ्ग्रह मूले तत्र गन्धवती पृथ्वी सा द्विविधा, नित्या नित्या चेति। नित्या परमाणुरूपा, अनित्या कार्यरूपा, पुनस्त्रिविधा शरीरेन्द्रियविषयभेदात्। शरीरम् अस्मदादीनाम् इन्द्रियं गन्धग्राहकं घ्राणं नासाग्रवर्ती, विषयः मृत्पाषाणादिः इति मूलग्रन्थे आसीत्। इदानीं दीपिकायां किम् उक्तम् इति पश्यामः। तत्र उद्देशक्रम अनुसारेण प्रथमं पृथ्व्याः लक्षणम् आह गन्धवती इति। नाम्ना पदार्थसङ्कीर्तनम् उद्देशः। उद्देशक्रमे च सर्वत्र एव इच्छा एव नियामिका। ननु सुरभि असुरभि अवयव आरब्धे द्रव्ये परस्परविरोधेन गन्धानुत्पादात् अव्याप्तिः न च तत्र गन्धप्रतीति अनुपपत्तिः इति वाच्यम्। अवयवगन्धस्यैव तत्र प्रतीतिसम्भवेन चित्रगन्धानङ्गीकारात् किञ्च उत्पन्नविनष्टघटादौ अव्याप्तिः इति चेत् न। गन्धसमानाधिकरण द्रव्यत्व अपरजातिमत्वस्य विवक्षितत्वात्। ननु जलादौ अपि गन्धप्रतीतेः अतिव्याप्तिः इति चेत् न। अन्वयव्यतिरेकाभ्यां पृथ्वीगन्धस्यैव तत्र बाणाङ्गीकारात्। ननु कालस्य सर्वाधारतया सर्वेषां लक्षणानां काले अतिव्याप्तिः इति चेत् न। सर्वाधारता प्रयोजकभिन्नसम्बन्धेन लक्षणत्वस्य विवक्षितत्वात्। तावत् वयं पश्यामः। अत्र इदानीं तत्र लक्षणप्रकरणे आदौ पृथ्व्याः लक्षणं तत्र उक्तमस्ति। तत्र उद्देशक्रमानुसारात् प्रथमं पृथ्व्याः लक्षणम् आह। तर्हि उद्देशे तत्र किम् आसीत्? द्रव्याणां निरूपणं, द्रव्याणां नाम्ना उल्लेखः आसीत्। द्रव्यगुणकर्म तत् द्रव्य इत्युक्ते पृथ्वी जल तेज वायु आकाश कालदिगात्ममनांसि इति नव एव द्रव्याणि इति अत्र उक्तं। द्रव्येषु प्रथमः द्रव्यम् अस्ति पृथ्वी। तर्हि तादृश उद्देशक्रमानुसारात् अत्र प्रथमं पृथ्व्याः लक्षणम् उच्यते। तर्हि उद्देशः नाम किम् इति अत्र दत्तमस्ति। नाम्ना पदार्थसङ्कीर्तनम् उद्देशः। केवलं नाम्ना पदार्थस्य उल्लेखनम् एव उद्देशः। यथा उद्देशग्रन्थे केवलं नाम्ना सङ्कीर्तनम् आसीत्, केवलं नामानि उक्तानि, अन्यत् किमपि न उक्तं। तत्र केवलं नामानि एव उक्तानि। द्रव्याणि नवद्रव्याणि, पृथ्वी पृथ्वी तेजो वायु आकाशकालदिगात्ममनांसि इति नवैव। तदनन्तरं पदार्थाः सप्तपदार्थाः इति केवलं नाम्ना उल्लेखः। तदेव वयम् उद्देशः इति वयं वदामः। नाम्ना पदार्थसङ्कीर्तनम् उद्देशः। उद्देशक्रमे च सर्वत्र इच्छा एव नियामिका। इत्युक्ते उद्देशक्रमे किमर्थं पृथ्वी किमर्थं प्रथमतया ग्रन्थकारेण पृथ्वी किमर्थम् उक्ता, तदनन्तरं पृथ्वी तेजो वायु इति क्रमः कथं, किमर्थम् एतादृशक्रमः इति चेत् सर्वत्र इच्छा एव नियामका। इत्युक्ते ग्रन्थकारस्य इच्छा एवम् आसीत् इति कृत्वा तेन क्रमेण ग्रन्थकारेण उक्तं। तर्हि इदानीम् अत्र पूर्वपक्षी पृच्छति, ननु सुरभि असुरभि अवयवारभे द्रव्ये परस्परविरोधेन गन्धानुत्पादात् अव्याप्तिः इति सः वदति। इदानीं कश्चन घटः अस्ति। घटस्य यदा उत्पत्तिः भवति तदानीं तत्र इत्युक्ते घटस्य निर्माणादौ इत्युक्ते अत्र काचित् शङ्का अस्ति।
कश्चन घटस्य निर्माणार्थम् अवयवाः सन्ति। घटस्य अवयवाः कपालद्वयम् आवश्यकं घटस्य निर्माणार्थं। तत्र कपालेषु अवयवाः सन्ति। इदानीं यदि एकः अवयवः सुगन्धी अस्ति, इत्युक्ते एकस्मिन् अवयवे सुगन्धः वर्तते, अपरः अन्यः अवयवः अस्ति यः दुर्गन्धी अस्ति, अवयवे दुर्गन्धः अस्ति इति, ताभ्यां द्वाभ्यां मिलित्वा यद् नूतनद्रव्यं जायते तत्र कः गन्धः भवति, दुर्गन्धः भवति वा सुगन्धः भवति वा इति। तर्हि न्यायमते विरुद्धौ गुणौ एकस्मिन् काले न तिष्ठतः। सुरभिगन्धः असुरभिगन्धः अनयोः विरोधः वर्तते, अतः विरुद्धौ गुणः न तिष्ठतः। अतः तस्मिन् घटे गन्धः न भवति वा, गन्धः न उत्पद्यते वा। यदि गन्धः न उत्पद्यते तर्हि गन्धवती पृथ्वी इति कथं लक्षणं वदति, तस्मिन् द्रव्ये न घटते खलु, अतः अव्याप्तिः अस्ति खलु अत्र। यतोहि विरुद्धयोः गुणयोः एकस्मिन् काले स्थानं नास्ति, अतः तत्र गन्धः न उत्पद्यते तस्मिन् द्रव्ये, अतः गन्धवती पृथ्वी इति कथं वक्तुं शक्यते, अतः अव्याप्तिः अस्ति खलु अत्र इति पृच्छति। अनन्तरं तर्हि इदानीं सिद्धान्ती तत्र वदति, अस्माकं इत्युक्ते न्यायमते चित्ररूपम् इति तत्र रूपं वर्तते, चित्ररूपम् इति इत्युक्ते तत्र वेरिगेटेड् कलर्स् इति चित्ररूपम् इति तैः अङ्गीक्रियते नैयायिकैः। परन्तु गन्धस्य विषये चित्रगन्धः इति किमपि नास्ति, चित्रगन्धः इति न स्वीक्रियते। तर्हि इदानीं यः घटः अस्ति तस्मात् घटात् यः गन्धः आगच्छति सः कुतः इत्युक्ते एकस्य गन्धस्य सुगन्धस्य दुर्गन्धेन नाशः भवति, तर्हि तयोः विरोधः अस्ति, अतः गन्धः न जायते इति वदामः। परन्तु घटे तु गन्धः अस्ति, सः गन्धः कुतः आयाति, गन्धः तु सः वदति न च तत्र गन्धप्रतीतिः अनुपपत्तिः इति न वाच्यम्, इत्युक्ते गन्धः नास्ति इति न वाच्यम् इति न वक्तव्यं। गन्धप्रतीतेः अनुपपत्तिः, गन्धप्रतीतिः प्रतीतेः ज्ञानं न भवति इति न वाच्यं। यतोहि तत्र केवलम् अवयवानां गन्धः, अवयवगन्धस्य एव तत्र मानसम्भवेन, इत्युक्ते तत्र केवलम् अवयवानां गन्धः अस्ति, न तु पूर्णद्रव्यस्य। अवयवेषु गन्धः अस्ति परन्तु पूर्णद्रव्ये गन्धः नास्ति, अतः पुनः अव्याप्तिः। अवयवेषु गन्धः इत्युक्ते एकस्मिन् अवयवे सुगन्धः अस्ति, तत्र गन्धः अस्ति, परन्तु सम्पूर्णद्रव्ये सुरभिगन्धस्य असुरभिगन्धस्य अनयोः परस्परविरोधेन गन्धः नास्ति सम्पूर्णद्रव्ये। अतः गन्धवती पृथ्वी इति कथं वदति, गन्धाभावः अस्ति खलु, अव्याप्तिः अस्ति खलु इति एका शङ्का। तदनन्तरं द्वितीया शङ्का अस्ति, किं च उत्पन्नविनष्टे घटादौ अव्याप्तिः इति चेत् न, इत्युक्ते अत्र अयं विषयः प्रमुखः विषयः अस्ति। यदा घटः उत्पद्यते तदानीं एकक्षणपर्यन्तं गुणः न भवन्ति, गुणाः न भवन्ति, क्रिया न भवन्ति। उत्पन्ने घटे क्षण एकं निष्क्रियं गुणराहित्यं च भवति, तदनन्तरमेव गुणः उत्पद्यते। यतोहि गुणस्य कारणम् अपेक्षितम्, अत्र द्रव्यमेव कारणम्, अतः तादृशद्रव्यं यावत्पर्यन्तं न उत्पद्यते तावत्पर्यन्तं गुणस्य उत्पत्तिः न भवति इति नैयायिकानां मतम्। अतः उत्पन्नक्षणे घटे गन्धाभावः वर्तते, अतः कथं गन्धवती पृथ्वी इति वदति इति अत्र शङ्का। एवं यदा घटः नश्यति तदानीमपि सा एव अवस्था, यदा घटः नष्टः तदानीं गन्धः नास्ति, तत्रापि गन्धः नास्ति, तत्र उभयत्र अव्याप्तिः भवति। एतादृश अव्याप्तिवारणार्थं
लक्षणे परिष्कारः अपेक्षितः अस्ति। गन्धवती पृथ्वी इति तावदेव वदामः चेत् न लभ्यते। तर्हि गन्धवत्वम् इत्यस्य अर्थः कः इति चेत् गन्धसमानाधिकरणद्रव्यत्व अपरजातिमत्वम् इति उक्तम्। अत्र अर्थः कः इति चेत् पृथिव्यां पृथ्वीत्वम् इति जातिः वर्तते। सा जातिः कुत्र वर्तते इति चेत् सा जातिः पृथिव्यां वर्तते यत्र गन्धः अपि वर्तते। गन्धस्य समानाधिकरणं, गन्धः यस्मिन् अधिकरणे पृथिव्यां वर्तते तत्रैव पृथ्वीत्वम् इति जातिः अपि वर्तते। द्रव्यत्वव्याप्यजातिमत्वम् इति अत्र उक्तं। गन्धसमानाधिकरणद्रव्यत्वव्याप्यजातिमत्वम् इत्युक्ते अत्र यत्र यत्र पृथ्वीत्वं तत्र तत्र द्रव्यत्वं खलु। तत्र पृथ्वीत्वम् इति व्याप्यम् अस्ति, द्रव्यत्वम् इति व्यापकम् अस्ति। यत्र यत्र पृथ्वीत्वं तत्र तत्र द्रव्यत्वं, तत्र गन्धसमानाधिकरणे पृथिव्यां द्रव्यत्वव्याप्यजातिमत्वं वर्तते पृथ्वीत्वं। तादृशपृथ्वीत्वं पृथ्व्यां वर्तते, अतः लक्षणसमन्वयः भवति। अतः गन्धवती पृथ्वी इत्युक्ते तत्र लक्षणपरिष्कारेण गन्धसमानाधिकरणद्रव्यत्वव्याप्यजातिमत्वं विवक्षितम्। पृथिव्यां पृथ्वीत्वम् इति जातिः वर्तते, जातिः पृथिव्यां वर्तते, तत्रैव गन्धः अपि वर्तते। तर्हि इदानीं यस्मिन् घटे इदानीं गन्धः नास्ति तत्रापि पृथ्वीत्वम् इति जातिः वर्तते। अत्र एतादृशस्थलेषु यत्र गन्धः नास्ति इति प्रतिपादितम्, उत्पन्ने विनिष्टे घटे इत्यत्र गन्धः नास्ति इति प्रतिपादितं, परन्तु तत्रापि पृथ्वीत्वम् इति जातिः वर्तते। तादृशजातिः यस्मिन् अधिकरणे वर्तते तत्रैव गन्धः अपि भवति अथवा भविष्यति। अतः समानाधिकरण्यं लब्धम्, अतः लक्षणं निर्दुष्टं लक्षणम्, अतः लक्षणसमन्वयः भवति। गन्धवती पृथ्वी इति लक्षणं सम्यक् अस्ति इति किञ्चित् परिष्कारेण साधनीयम्। इदानीं ततः अग्रे वदति, ननु जलादौ अपि गन्धप्रतीतेः अतिव्याप्तिः इति चेत् न। अन्वयव्यतिरेकाभ्यां पृथ्वीगन्धस्यैव तत्र मानाङ्गीकारात्। ननु तथापि कालस्य सर्वाधारतया सर्वेषां लक्षणानां तत्र अतिव्याप्तिः इति चेत् न। सर्व आधारता प्रयोजकसम्बन्धभिन्नसम्बन्धेन लक्षणस्य अभिधानात् पृथ्वीं विभजते सा द्विविधा इति। नित्यत्वं ध्वंसप्रतियोगित्वम् अनित्यत्वम्। इदानीम् अव्याप्तिशङ्का इति आसीत्, इदानीम् अतिव्याप्तिशङ्का। अतिव्याप्तेः वारणम्। अतिव्याप्तिः कुत्र भवति इति चेत् जलादौ अतिव्याप्तिः भवति। जलेषु अपि गन्धस्य प्रतीतिः कदाचित् भवति। यदा वयं पूजां कुर्मः तदानीं तत्र यत् जलम् अस्ति तत् जलं, तस्मिन् जले गन्धस्य प्रतीतिः भवति। यदा तत्र इत्युक्ते तत्र जले अपि कदाचित् गन्धस्य प्रतीतिः भवति खलु। तर्हि गन्धस्य प्रतीतिः भवति चेत् गन्धवती पृथ्वी इति लक्षणस्य अतिव्याप्तिः जलादौ अपि भवति खलु। तर्हि अत्र यथा शीतलजले सुगन्धिजले गन्धः अनुभूयते, तर्हि जलमपि पृथ्वी भवेत् खलु इति चेत् न। अन्वयव्यतिरेकनियमेन ज्ञायते। अन्वयः इत्युक्ते तत्सत्त्वे तत्सत्त्वम् अन्वयः, तदभावे तदभावः व्यतिरेकः इत्युक्ते तत्र पृथ्वीसत्त्वे गन्धसत्त्वं, पृथ्वी अभावे गन्धाभावः। तर्हि जलादिषु गन्धसत्त्वं कथं लभ्यते इति चेत् पृथ्वीसम्बद्धसत्त्वे एव जलादिषु गन्धसत्त्वं लभ्यते। पृथिव्याः सम्बन्धः जलादिषु वर्तते चेत् गन्धसत्त्वं लभ्यते। पृथ्व्यादिषु जलादिषु पृथ्वी सम्बन्ध अभावः वर्तते चेत् गन्धाभावः अपि वर्तते। अतः अन्वयव्यतिरेकाभ्यां पृथ्वीगन्धस्यैव तत्र मान अङ्गीकारात् इत्युक्ते पृथ्व्यामेव गन्धस्य
प्रमाणमस्ति, अन्यत्र नास्ति। अन्यत्र पृथ्वी वर्तते चेदेव गन्धस्य अनुभवः भवति। जलादिषु अपि पार्थिवकणाः सन्ति, यथा पुष्पकणाः सन्ति अथवा सुगन्धकणाः सन्ति, पार्थिवकणाः सन्ति इति कृत्वा एव गन्धस्य अनुभवः भवति। यत्र पार्थिव अंशाः सन्ति तत्रैव गन्धस्य अनुभवः। जले यः गन्धः स तु औपाधिकः अस्ति, न तु स्वाभाविकः। स्वाभाविकः नास्ति, तत्र पार्थिवकणाः सन्ति इति कृत्वा एव गन्धस्य अनुभवः। ननु तथापि कालस्य सर्वाधारतया सर्वेषां लक्षणानां तत्र अतिव्याप्तिः इति चेत् न। पुनः अत्र शङ्का अस्ति, वयं वदामः कालः सर्वस्य आधारः इति। तर्हि कालः सर्वस्य आधारः इति चेत् गन्धवती पृथ्वी इति यदा वदामः, गन्धस्य अपि आधारः कालः अस्ति। अतः गन्धः काले अपि वर्तते खलु। गन्धः काले वर्तते चेत् तर्हि गन्धवती पृथ्वी इत्येव वयं वदामः चेत् तत्र काले अपि गन्धः गच्छति इति कृत्वा अतिव्याप्तिः भवति खलु, लक्षणस्य अतिव्याप्तिः भवति खलु। तर्हि दोषः अस्ति खलु, यतोहि कालः सर्वस्य आधारः। तर्हि सर्वेषु लक्षणेषु एतादृश अतिव्याप्तिः भवति, सर्वेषां लक्षणानां तत्र अतिव्याप्तिः भवति। यतोहि तत्र कालः जगतः सर्वं वस्तु धारयति, अतः गन्धः अपि काले अस्ति। तर्हि कालः अपि पृथ्वी भवेत् तर्हि न। तर्हि तत्र सम्बन्धस्य योजनं कुर्मः। लक्षणे समवायसम्बन्धेन गन्धः पृथिव्यामेव वर्तते, न तु काले। तर्हि कालिकसम्बन्धः इति भिन्नः। गन्धः काले कालिकसम्बन्धेन भवति, परन्तु गन्धः कालिकसम्बन्धेन पृथिव्यां न वर्तते। गन्धः समवायसम्बन्धेन पृथिव्यां वर्तते। अतः सम्बन्धभेदेन अतिव्याप्तिः निवारिता। तर्हि तत्र पृथिव्यां गन्धः कालिकसम्बन्धेन नास्ति, परन्तु समवायसम्बन्धेन वर्तते। अतः अतिव्याप्तिः नास्ति। भिन्नसम्बन्धेन वर्तते इति कृत्वा अतिव्याप्तिः नास्ति। पृथ्वीं विभजते सा द्विविधा इति। नित्यत्वं, ध्वंसप्रतियोगित्वम्, अनित्यत्वं। तर्हि इदानीं पृथ्वी द्विविधा इति उक्तं, नित्या पृथ्वी, अनित्या पृथ्वी इति। तर्हि नित्यत्वं नाम किम्, अनित्यत्वं नाम किम् इत्यत्र उक्तमस्ति। नित्यत्वम् इत्युक्ते ध्वंस प्रतियोगित्वं। यस्य नाशः भवति तस्य उत्पत्तिः कदापि न भवति। इत्युक्ते यस्य उत्पत्तिनाशः नास्ति सः नित्यः। तदेव तत्र नैयायिकभाषया उक्तं ध्वंस अप्रतियोगित्वं। यद् ध्वंसस्य अप्रतियोगी भवति सः नित्यः। यः ध्वंसस्य प्रतियोगी, ध्वंसः इत्युक्ते अभावः। इदानीं घटाभावः अस्ति, घटस्य अभावः अस्ति। यदा घटः उत्पद्यते तदानीं सः अभावः नश्यति। तर्हि घटः प्रतियोगी अस्ति, घटाभावः अनियोगी अस्ति। अभावस्य प्रतियोगी घटः, घटाभावस्य प्रतियोगी घटः। घटः उत्पद्यते, नश्यते, अतः घटः अनित्यः। परन्तु आकाशाभावस्य प्रतियोगी नास्ति। आकाशाभावस्य प्रतियोगी आकाशः नास्ति, यतोहि आकाशः नित्यः अस्ति। आकाशः नित्यः अस्ति, सर्वत्र वर्तते, तस्य अभावः एव नास्ति। अतः नित्यत्वं नाम ध्वंस अप्रतियोगित्वं नित्यत्वं। पृथ्वी नित्या इति उक्तं। तत्र नित्या पृथ्वी परमाणुः एव नित्या पृथ्वी। पार्थिवपरमाणवः नित्यरूपेण वर्तन्ते। अनित्या पृथ्वी कार्यरूपा। नित्यं नाम यस्य विनाशः कदापि न भवति, यथा परमाणवः। अनित्यं नाम यस्य विनाशः अवश्यमेव भवति, यथा घटः इत्यादयः, तेषां नाशः सर्वदा भवति।
तर्हि पुनः तत्र तर्कसङ्ग्रहे तत्र उक्तमस्ति पुनः त्रिविधा शरीरेन्द्रियविषयभेदात् शरीरमस्मदादीनाम् इन्द्रियं गन्धग्राहकं घ्राणं नासाग्रवर्ति विषयः मृत् पाषाणादिः। तर्हि अत्र प्रकारान्तरेण विभज्यते। तर्हि पृथ्वी नित्या अनित्या इति अत्र उक्तमस्ति। इदानीं भिन्नरीत्या अपि विभजनं कर्तुं शक्यते। अत्र किमस्ति भिन्नरीत्या इत्युक्ते तत्र शरीरेन्द्रियविषयभेदः। शरीरेन्द्रियविषयभेदेन यथा पार्थिवशरीरं पार्थिव इन्द्रियं पार्थिवविषयः। पार्थिवशरीरम् इत्युक्ते अस्माकं शरीरम् अस्मदादीनां शरीरं पार्थिवशरीरं मनुष्याणां पक्षिणां पशूनां शरीरं पार्थिवशरीरम्। अस्माकम् इन्द्रियं पार्थिव इन्द्रियं गन्धग्राहकं घ्राणं पार्थिव इन्द्रियं नासिकायाः अग्रभागे वर्तते पार्थिव इन्द्रियं। पार्थिवविषयः इत्युक्ते मृत्तिका पाषाणखण्डः इत्यादयः विषयः पार्थिवविषयः। अतः अत्र पृथ्व्याः विभजनं शरीराधारेण इन्द्रियाधारेण विषयाधारेण विभजनं शक्यते। तदेव भिन्नरीत्या विभजनं। ततः अग्रे उक्तम् आत्मनः भोगायतनं शरीरं यदवच्छिन्न आत्मनि भोगः जायते तद् भोगायतनं। सुखदुःख अन्यतर साक्षात्कारः भोगः। शब्देतर उत्पूत गुणानाश्रयत्वे सति ज्ञानकारणमनस्संयोग आश्रयत्वम् इन्द्रियत्वं शरीरेन्द्रिय भिन्नविषयः। एवं च गन्धवत् शरीरं पार्थिवशरीरं गन्धवत् इन्द्रियं पार्थिवेन्द्रियं गन्धवान् विषयः पार्थिवविषयः इति तल्लक्षणं बोध्यं। पार्थिवशरीरं दर्शयति शरीरम् इति, इन्द्रियं दर्शयति इन्द्रियम् इति, गन्धग्राहकम् इति प्रयोजनकथनं, घ्राणम् इति संज्ञा, नासाग्र इति आश्रयोक्तिः। एवम् उत्तरत्र ज्ञेयं पार्थिवविषयं दर्शयति मृत् पाषाण इति। इदं वयम् अग्रिमसप्ताहे स्वीकुर्मः भगिनि। बहु किमपि वक्तव्यम् अत्र। आम् आम् उत्तममस्ति भगिनि, एकवारं पुनः पश्यामि। हा सम्यक्। अत्र अहं रेकार्डिङ्ग् स्थगनं करोमि। आम्